शनैश्चरः शिरो रक्षेत् मुखम् भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम् गोनासिकाम् रक्षेत् कर्णम् मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयम् कृष्णः कुक्षिम् शुष्कोदरस्तथा कटिम् मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घौ मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदम् कवचम् दिव्यम् सर्वपीडाहरम् नृणाम् पठति श्रद्धया युक्तः